ओम जगत मात्र नमः सर्वांगे। ओम महालक्ष्मी मंत्रस्य अत्रे ऋषिः, त्रिपुर सुंदर लक्ष्मी देवता, ओम बीजं श्रीं शक्ति महादरिद्र नाशने खडंग नाशे विनियोगः। श्रीं अंगुष्ठाभ्यां नमः, हृदयाय नमः, श्रीं तर्जनीभ्यां स्वाहा, शिरसे स्वाहा। ओम ह्रूं मध्याह्ने वौषट्, शिखाय वौषट्, अनामिकाभ्यां हुं, कवचाय हुं, श्रूं कनिष्ठाभ्यां हुं, पद्मासनं पद्मपृष्ठं पद्माक्षी पद्मधारी ओम नमः। ओम वामदेव रूपे नमः शिरसि, महापंक्ति छन्दसे नमः मुखे, सदाशिवाय नमः हृदि, बीजात्मन नमः गुह्यो। ओम नमः सप्तर्षे नमः पादयो, कीलकाय नमः सर्वांगे। लक्ष्मी क्षीर समुद्र श्रीरंग धामेश्वरी दासीभूत समस्त देव वनितां लोकैक दीपां पुरां श्रीमन्मन्द कटाक्ष लब्ध विभव ब्रह्मेन्द्र गङ्गाधरां त्रैलोक्य कुटुम्बिनी सरसिजां वन्दे। अस्य श्री कलामातृका मन्त्रस्य प्रजापति ऋषिः, गायत्री छन्द, श्रीमातृका शारदा देवता, फल बीजानि सुरासतयो श्री श्री महालक्ष्मी पूजांग तेन कलामातृका नाशिनी विनियोगः। ओम प्रजापति ऋषे नमः शिरसि, गायत्री छन्द मुखे, शारदा देवता हृदये, भाग्य विजय ଆଉ ओम गांगां अंगुष्ठाभ्यां नमः हृदये, ଭୋଗ ଲଗେଇ ओम तदनिभ्यं स्वाहा, शिरसे स्वाहा। ओम मध्यमेत शिखाय वौष, ऐं ऐं अनामिकाभ्यां हुं, कवचाय हुं। ओम ऐं गणाय। ओम महापरदा। ସେଇ ଯେ ଠାକୁର ମାନେ ଏଇ ଯେଉଁ ଆମର ଏଇ ଯେଉଁ ହୋମ ହବ, ହୋମ ହେଇନି, ମାନେ ପାଠ ଚାଲିଛି ନା ଠାକୁରଙ୍କର ସବୁ ପୂଜା ଟିକେ। ନା।